निगमाय सुकर्म बोधिने मुनये जैमिनये च सूत्रिणे शबराय च भाष्यकारिणे नम ईशाय कुमारिलात्मने। श्री गुरुभ्यो नमः। यत्कृपालेशमात्रेण पुरुषार्थचतुष्टयं प्राप्यते तमहं वन्दे गोविन्दं भक्तवत्सलम् अनन्तगुणसम्पन्नम् अनन्तभजनप्रियम् अनन्तरूपिणं वन्दे गुरुमानन्दरूपिणम्। यजेत स्वर्गकामः इत्यादि वाक्येन स्वर्गमुद्दिश्य विधीयते इति पूर्वमुक्तम्। तर्हि केन पदेन विधीयते? विधायक प्रत्ययः कः? तस्य स्वरूपं किम्? प्रत्ययस्य अर्थः कः? कथं विधीयते इत्येवं प्रकारेण निरूपणम् अग्रे भवति। ग्रन्थस्य पंक्तिः इत्थं भवति। तथा हि यजेत इत्यत्र अस्ति अंशद्वयम्। यजित् धातुः प्रत्ययश्च। तत्र प्रत्यये अपि अस्ति अंशद्वयम्। आख्यातत्वं लिङ्त्वं च। आख्यातत्वं च दशसु लकारेषु विद्यते। लिङ्त्वं पुनः केवलं लिङि एव। तत्र आख्यातत्वलिङ्त्वाभ्यां भावनैव उच्यते। भावना नाम भवितुः भवनानुकूलः भावकव्यापारविशेषः। सा च द्विविधा, शाब्दी भावना आर्थी भावना च इति। तत्र पुरुष प्रवृत्त्यनुकूल भावक व्यापार विशेषः शाब्दी भावना, सा च लिङ्त्वांशेन उच्यते। लिङः श्रवणे अयं मां प्रवर्तयति, मत् प्रवृत्त्यनुकूल व्यापारवान् अयम् इति नियमेन प्रतीयमानत्वात्। यच्च यस्मात् प्रतीयते तत् तस्य वाच्यम्। यथा गोशब्दस्य गोत्वम्। स च पुरुष प्रवृत्त्यनुकूल व्यापार विशेषः लोके पुरुषनिष्ठः अभिप्राय विशेषः। वेदे तु पुरुषाभावात् लिङादि शब्दनिष्ठ एव इति ग्रन्थगता पंक्तिः। सम्प्रति विवरणं पश्यामः। यजेत स्वर्गकामः इति विधिवाक्यं। विधायकपदं भवति यजेत इति। स्वर्गकामः इति पदं लक्षणया स्वर्गरूपं फलं समर्पयति। तथा च यागेन स्वर्गं भावयेत् इति प्रकृतवाक्यस्य अर्थः। तत्र विधायक प्रत्ययः कः इति निरूपणं क्रियते। यजेत इत्यस्मिन् पदे द्वौ अंशौ स्तः, द्वौ भागौ स्तः। यज इति धातुः, तिङ् इति प्रत्ययः। तिङ् इति प्रत्ययेऽपि द्वौ अंशौ स्तः, अर्थात् धर्मद्वयं भवति। द्वौ धर्मौ भवतः। कः धर्मः इत्युक्ते आख्यातत्वमिति एकः धर्मः, लिङ्त्वम् इति अपरः धर्मः। आख्यातत्वम् आख्याते भवति, एवं लिङ्त्वम् लिङ्लकारे भवति। एवम् आख्यातेन लिङा च भावना उच्यते। एवञ्च तिङ् इति प्रत्ययस्य अर्थः भवति भावना। तिङ् प्रत्यये विद्यमानस्य आख्यात प्रत्ययस्य आख्यात अंशस्य अर्थः भवति भावना। एवं लिङ् इति अंशस्य अर्थः भवति भावना। आख्यातत्वं कुत्र भवति इत्युक्ते आख्यातत्वं दशसु लकारेषु भवति। लट् लिट् इत्यादि ये च दशलकाराः सन्ति, सर्वत्र आख्यातत्वं भवति। आख्याते विद्यमानः धर्मः आख्यातत्वम्। आख्यातस्तु तिङस्मृतः इति आख्यातप्रत्ययो नाम तिङ् प्रत्ययः। एवं लिङ्त्वं कुत्र भवति इत्युक्ते लिङ्लकारे भवति। लिङ् इति उपलक्षणं। तर्हि लिङ् इति यत्र प्रयोगः क्रियते तत्र केवलं लिङ्लकारमात्रस्यैव ग्रहणं न, अपि तु लेट्लकारस्यापि ग्रहणं, लोट्लकारस्यापि ग्रहणम्, एवं तव्यत् अनियर् इत्यादि प्रत्ययानामपि ग्रहणं कर्तव्यम्। एवं लिङादि प्रत्ययेषु विद्यमानः धर्मः लिङ्त्वम्। अग्रे भावनायाः निरूपणं क्रियते। भावना नाम भवितुः भवनानुकूलः भावकव्यापारविशेषः इति। भवितुः उत्पद्यमानस्य स्वर्गादिफलस्य भवनानुकूलः। भवनं नाम उत्पत्तिः, अनुकूलत्वं नाम जनकत्वम्। एवं भवनानुकूलः नाम उत्पत्त्यनुकूलः, तत्प्राप्त्यनुकूलः। भावकः भावकस्य आचार्यादि पुरुषस्य भावयितुः व्यापारविशेषः। प्रयत्नरूपः यः व्यापारविशेषः, प्रेरणारूपः यः व्यापारविशेषः, सैव भावना। प्रकृते व्यापारविशेषः इति पदं प्रयुक्तम्।
कुतः इत्युक्ते व्यापारः द्विविधः भवति। आत्मनिष्ठः व्यापारः एवं शरीरनिष्ठः व्यापारः इति। प्रकृते केवलम् आत्मनिष्ठव्यापारस्यैव ग्रहणम्, अतः व्यापारविशेषः इति पदं प्रयुक्तम्। सा भावना द्विविधा भवति, शाब्दी भावना, आर्ती भावना इति। पुरुषप्रवृत्त्यनुकूलः भावकस्य व्यापारविशेषः सः शाब्दी भावना। पुरुषप्रवृत्त्यनुकूलः पुरुषे शिष्यादि रूपे पुरुषे प्रवृत्तिजनकः कृतिजनकः भावकस्य आचार्यादि पुरुषस्य यः व्यापार विशेषः प्रेरणारूपः प्रवर्तनारूपः वा व्यापार विशेषः सैव शाब्दी भावना। एवं लिंग प्रत्ययस्य अर्थः भवति शाब्दी भावना। शिष्यादि पुरुषे कृतिजनकः आचार्यादि निष्ठः व्यापार विशेषः शाब्दी भावना। अग्रे ग्रंथस्था पंक्तिः भवति यत् यस्मात् प्रतीयते तत् तस्य वाच्यम् इति। यत् यः अर्थः यस्मात् शब्दात् प्रतीयते ज्ञायते तत् अर्थः तस्य शब्दस्य वाच्यम् नाम अर्थः। अर्थात् यः पदार्थः येन शब्देन ज्ञायते सः अर्थः तस्य शब्दस्य अर्थो भवति इति। यथा पुस्तकरूपः पदार्थः पुस्तकशब्देन ज्ञायते, अतः तत् पुस्तकं पुस्तकशब्दस्य अर्थो भवति इति। प्रकृते कः सम्बन्धः इत्युक्ते यत् शब्दभावना यस्मात् प्रतीयते लिङ् शब्दात् प्रतीयते तत् शब्दभावना तस्य लिङ् प्रत्ययस्य वाच्यम् अर्थः इति। यतः शब्दभावना लिङ्गः श्रवणे प्रतीयते, अतः लिङ् प्रत्ययस्य अर्थः शब्दभावना इति। एवं लिङ् श्रवणे कीदृशबोधः भवति इत्युक्ते अयं मां प्रवर्तयति, अयम् आचार्यः मां शिष्यं प्रवर्तयति इति बोधः भवति। अथवा मत्प्रवृत्त्यनुकूलव्यापारवान् अयं, मयि प्रवृत्तिजनकः कृतिजनकः व्यापारवान् अयम् आचार्यः इत्येवम् आकारेण वा बोधः भवति। एवं ग्रन्थस्य पंक्तिं पश्यामः। तथा हि इति पूर्वम् उक्तस्य उपपादनं क्रियते, विवरणं क्रियते, तदा तथा हि इति पदस्य प्रयोगः। पूर्वं वेदवाक्येन स्वर्गमुद्दिश्य विधीयते इत्युक्तं, विधानं कथम् इति उपपादनं प्रकृते क्रियते, अतः तथा हि इत्युक्तम्। यजेत इत्यत्र अस्ति अंशद्वयम्। यजेत इति तिङन्तं पदम्, अस्मिन् पदे द्वौ अंशौ भवतः। यजि धातुः प्रत्ययश्च, यज इति धातुः भवति, अयं धातुः एकः अंशः, अनन्तरं तिङ् प्रत्ययः इति अपरः अंशः, एवं द्वौ अंशौ भवतः यजेत इत्यस्मिन् पदे। तत्र प्रत्यये अपि अस्ति अंशद्वयम्। तिङ् इति प्रत्यये द्वौ अंशौ भवतः, आख्यातत्वं लिङ्त्वं च द्वौ धर्मौ भवतः। तिङ् इति प्रत्यये धर्मद्वयं भवति। किं धर्मद्वयम् इत्युक्ते आख्यातत्वमिति एकः धर्मः, लिङ्त्वम् इति अपरः धर्मः। आख्यातत्वं च दशसु लकारेषु विद्यते। आख्यातत्वं कुत्र भवति, किं निष्ठम् इत्युक्ते दशसु लकारेषु विद्यते। सर्वेषु अपि लकारेषु आख्यातत्वं भवति। यतः आख्यातप्रत्ययः नाम तिङ् प्रत्ययः, अतः आख्यातत्वं सर्वेषु अपि लकारेषु भवति। लिङ्त्वं पुनः केवलं लिङि एव। लिङ्त्वं कुत्र भवति, केवलं लिङ् लकारे भवति। अर्थात् लट् इत्यादिषु लिङ्त्वं न भवति। लट् लकारे केवलम् आख्यातत्वांशः भवति, परन्तु लिङ् लकारे लिङ्त्वमपि भवति आख्यातत्वमपि भवति। तत्र आख्यातत्वलिङ्त्वाभ्यां भावना एव उच्यते। आख्यातत्वं लिङ्त्वम् इति शक्ततावच्छेदकम्, तादृश धर्म विशिष्ट तिङ् भावना उच्यते। अर्थात् तिङ् प्रत्ययस्य अर्थः भवति भावना। आख्यातत्वरूपेण तिङ् प्रत्ययः भावनां ब्रूते, एवं लिङ्त्वरूपेण तिङ् प्रत्ययः भावनां ब्रूते इत्यर्थः। भावनायाः लक्षणं किम् इत्युक्ते भावना नाम भवितुः भवनानुकूलः भावकव्यापारविशेषः। भावना इति पदस्य विवरणं क्रियते। भवितुः भवनानुकूलः भावकव्यापारविशेषः। भवितुः उत्पद्यमानस्य फलस्य, भवनानुकूलः
तत्प्राप्त्यनुकूलः फलजनकः भावकस्य आचार्यादिपुरुषस्य यः व्यापारविशेषः सैव भावना सा च द्विविधा भावना द्विविधा भवति शाब्दी भावना अर्थी भावना च इति शब्द भावना अर्थ भावना इति द्विविधा भवति एवं पूर्वं यत् भावना लक्षणम् उक्तं तत् उभयत्र अन्वेति शब्द भावनायामपि अन्वेति अर्थ भावनायामपि अन्वेति अर्थात् प्रेरणायामपि अन्वेति प्रवृत्तौ अपि अन्वेति शब्द भावनायाः लक्षणं किम् इत्युक्ते पुरुष प्रवृत्त्यनुकूलः भावक व्यापार विशेषः शाब्दी भावना पुरुषे शिष्यादि पुरुषे प्रवृत्तिजनकः कृतिजनकः भावकस्य आचार्यादि पुरुषस्य यः व्यापार विशेषः प्रेरणा रूपः यः व्यापार विशेषः सैव शाब्दी भावना सा च लिङ् त्वांशेन उच्यते लिङ् इति प्रत्ययस्य अर्थः भवति शब्द भावना लिङ् विशिष्ट तिङ् प्रत्ययस्य अर्थः भवति शब्द भावना लिङ्गः श्रवणे अयं मां प्रवर्तयति मत्प्रवृत्त्यनुकूल व्यापारवान् अयम् इति नियमेन प्रतीयमानत्वात् शब्द भावना कुतः लिङ् प्रत्ययस्य अर्थः इत्युक्ते लिङ् प्रत्यये श्रुते एतादृश अर्थः प्रतीयते अयं मां प्रवर्तयति अयम् आचार्यः मां शिष्यं प्रवर्तयति इत्येवं रूपेण वा अथवा मत्प्रवृत्त्यनुकूल व्यापारवान् अयं मयि प्रवृत्तिजनकः व्यापार विशिष्टः अयम् आचार्यः इत्येवं प्रकारेण वा प्रतीतिर्भवति ज्ञानं भवति अतः लिङ् प्रत्ययस्य अर्थः शब्द भावना अत्र कश्चन नियमः प्रदर्श्यते यच्च यस्मात् प्रतीयते तत् तस्य वाच्यम् यथा गोशब्दस्य गोत्वम् मीमांसकाः जातौ शक्तिम् अङ्गीकुर्वन्ति एवं गौः इति शब्दस्य अर्थः भवति गोत्वम् यः गोत्ररूपः अर्थः यस्मात् शब्दात् प्रतीयते गौः इति शब्दात् प्रतीयते अतः तत् गोत्ररूपः अर्थः तस्य गौः इति शब्दस्य वाच्यम् अर्थः भवति शब्द भावना लिङ् प्रत्ययेन प्रतीयते अतः शब्द भावना लिङ् प्रत्ययस्य अर्थः इति समन्वयः स च प्रवृत्त्यनुकूल व्यापार विशेषः लोके पुरुषनिष्ठः अभिप्राय विशेषः अभिप्रायो नाम इच्छा विशेषः भवति लौकिकवाक्ये पुरुषनिष्ठः पुरुषे विद्यमानः इच्छा विशेषः प्रवृत्त्यनुकूल व्यापार विशेषः प्रवृत्तिजनकः कृतिजनकः यः प्रेरणारूपः व्यापार विशेषः लोके लौकिकवाक्ये पुरुषनिष्ठः भवति वेदे तु पुरुषाभावात् लिङ्गादि शब्दनिष्ठ एव वेदे वेदवाक्यं तु पुरुषेण रचितं नास्ति पुरुषग्रथितं नास्ति इत्यतः पुरुषे विद्यमानः इच्छा विशेषः इति वक्तुं न शक्यते अतः लिङ्गादि शब्दे विद्यमानः धर्म विशेषः इति स्वीक्रियते अभी तक यजेत इस तरह का पद में विधान करने का अंश क्या है विचार कर रहे थे तथा ही इस पद से उपादान कर रहे हैं विवरण कर रहे हैं यजेत इत्यत्र अस्ति अंशद्वयम् यजेत इस पद में दो अंश है दो भाग है यजि धातु प्रत्ययश्च यजि धातु है और तिङ् प्रत्यय है तत्र प्रत्यय अपि अस्य अंशद्वयम् प्रत्यय में दो अंश है दो धर्म है आख्यातत्वम् लिङ्त्वम् च आख्यातत्वम् ऐसा एक धर्म है लिङ्त्वम् ऐसा दूसरा धर्म है आख्यातत्वं तो दशसु लकारेषु विद्यते संस्कृत में 10 लकार है पूरा 10 लकार में आख्यातत्व अंश रहता क्योंकि आख्यात माने तिङ् प्रत्यय इसलिए हर एक तिङ् प्रत्यय में आख्यातत्व धर्म रहता लिङ्त्वम् पुनः केवलम लिङ्गि एव लिङ्त्वम् ऐसा धर्म लिङ् लकार में रहता है लिङ् लकार माने सिर्फ लिङ् लकार को लेना नहीं है अभी तो लेट लकार को लेना है लोट लकार को लेना है तव्यत अनियर वगैरह प्रत्यय को लेना है विधान करने के लिए जो भी प्रत्यय है उन सबको लेना है तत्र आख्यातत्व लिङ्त्वाभ्याम भावना एव उच्यते आख्यात प्रत्यय का लिङ् प्रत्यय का अर्थ है भावना अर्थात तिङ् प्रत्यय का अर्थ है भावना भावना नाम भवितुः भवनानुकूलः भावक व्यापार विशेषः जो स्वर्ग वगैरह फल की उत्पत्ति होती है उस फल का उत्पादन के लिए जो भी व्यापार है उसको भावना कहते हैं माने पहले प्रयत्न रहेगा प्रयत्न शारीरिक क्रिया होती है
क्रिया के बाद फल की उत्पत्ति होती है। फल से पहले जो शारीरिक क्रिया है, क्रिया से पहले जो कृति है, उसको भावना कहते हैं। भावना का दो प्रकार है, शब्द भावना, अर्थ भावना। ऐसा पुरुष प्रवृत्ति अनुकूल भावक व्यापार विशेष शाब्दी भावना। शिष्य वगैरह पुरुष में प्रवृत्ति कराने वाला जो भी व्यापार है, आचार्य वगैरह में रहने वाला जो व्यापार विशेष है, उसको शब्द भावना कहते हैं। लिंग तो अंशेन उच्यते। लिंग प्रत्यय का अर्थ है शब्द भावना। लिंगः श्रवणे अयम माम प्रवर्तयति मत प्रवृत्ति अनुकूल व्यापारवान अयम इति नियमेन प्रतीयमानत्वात्। लिंग शब्द जब सुनेंगे तब अयम माम प्रवर्तयति, मत प्रवृत्ति अनुकूल व्यापारवान अयम, मेरी प्रवृत्ति का जनक जो व्यापार है, उस तरह का व्यापार इन आचार में है, ऐसा जाना था। इसलिए लिंग प्रत्यय का अर्थ है शब्द भावना। यस यस्मात् प्रतीयते तत्तस्य वाच्यम गो शब्द से गोत्वम। मीमांसा लोग जाति में शक्ति अंगीकार करते हैं, जाति ही अर्थ है, इसलिए गौ शब्द का अर्थ है गोत्वम। गोत्वम ऐसा अर्थ गो शब्द से प्रतीत होता है, इसलिए गौ शब्द का अर्थ है गोत्वम। ऐसा ही लिंग प्रत्यय से शब्द भावना प्रतीत होती है, इसलिए शब्द भावना लिंग प्रत्यय का अर्थ है। सच प्रवृत्ति अनुकूल व्यापार विशेषः लोके पुरुषनिष्ठः अभिप्राय विशेषः। शब्द भावना जो है वो पुरुष में रहने वाला अभिप्राय विशेष है, इच्छा विशेष है, इच्छा रूप में मानते लोक में शब्द भावना को। वेदे तो पुरुषाभावात लिंगादि शब्द निष्ठा एवं। वेद वाक्य क्या है, वो पुरुष से रचित नहीं, इसलिए इच्छा रूप से नहीं मानते। वेद में तो लिंग वगैरह शब्द में रहने वाला धर्म है, ऐसा मानते। सर्वेभ्यः धन्यवादाः।